ನಮಸ್ಕಾರ ನನ್ನೆಲ್ಲ ಅಧ್ಯಾತ್ಮ ಬಂಧುಗಳಿಗೆ ಶುಭ ಶುಕ್ರವಾರ. ಸ್ನೇಹಿತರೆ, ಈ ದಿನ ವಸುಂಧರಾ ಸ್ತೋತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡೋಣ. ಕಾರಣ, ಈ ದಿನ ಆಷಾಢ ಶುಕ್ರವಾರ. ಆಷಾಢ ಮಾಸದ ಶುಕ್ರವಾರ ಜ್ಯೇಷ್ಠ ಲಕ್ಷ್ಮೀ ದೇವಿ ಪೂಜೆಯನ್ನು ಮಾಡುವಂಥದ್ದು ವಿಶೇಷವಾಗಿ ನಮ್ಮಲ್ಲಿರುವಂತಹ ದಾರಿದ್ರ್ಯ ನಿವಾರಣೆಗೋಸ್ಕರವಾಗಿ, ಕಷ್ಟ ನಿವಾರಣೆಗೋಸ್ಕರವಾಗಿ ಜ್ಯೇಷ್ಠ ಲಕ್ಷ್ಮೀ ಪೂಜೆಯನ್ನು ಈ ಆಷಾಢ ಮಾಸದಲ್ಲಿ ಬರುವಂಥ ಎಲ್ಲ ಶುಕ್ರವಾರಗಳು ಕೂಡ ನಾವು ಆಚರಣೆ ಮಾಡ್ತೀವಿ. ಅಂಥ ಒಂದು ಶುಭ ದಿನದಲ್ಲಿ ನಾವು ಈ ದಿನ ಮಹಾಲಕ್ಷ್ಮಿಯ ಸ್ವರೂಪವಾಗಿ ವಸುಂಧರಾ ಸ್ತೋತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡೋಣ. ತುಂಬ ವಿಶೇಷವಾದಂಥ ಒಂದು ಸ್ತೋತ್ರ ಇದು. ಸೌಮ್ಯ ರೂಪಿಯಾದಂಥ ದೇವಿಯನ್ನು ಪ್ರಾರ್ಥನೆಯನ್ನು ಮಾಡುವಂಥದ್ದು. ನಿಮ್ಮ ಮನಸ್ಸಿನ ಇಚ್ಛೆಗಳೆಲ್ಲವೂ ಕೂಡ ತಾಯಿ ನೆರವೇರಿಸ್ಕೊಡ್ಲಿ ಅಂತ ಹೇಳಿ ಪ್ರಾರ್ಥನೆಯನ್ನು ಮಾಡ್ತಾ ದೇವಿಯ ವಿಶೇಷ ಶ್ಲೋಕವನ್ನು ಪಾರಾಯಣ ಮಾಡೋಣ. ಬನ್ನಿ, ಶ್ಲೋಕವನ್ನು ನಾನು ಡಿಸ್ಕ್ರಿಪ್ಷನಲ್ಲಿ ಅಥವಾ ಸ್ಕ್ರೀನ್ ಮೇಲೆ ಕೊಟ್ಟಿರ್ತೀನಿ, ನೀವು ನನ್ನ ಜೊತೆ ಕೂಡ ಪಾರಾಯಣವನ್ನು ಮಾಡಬಹುದು. ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्रीवसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्री वसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्री वसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्री वसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्री वसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्री वसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्री वसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्री वसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्री वसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्री वसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्री वसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्री वसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्री वसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्री वसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्री वसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्री वसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्री वसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरीवरा। ॐ नमः श्री वसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरी वरा। ॐ नमः श्री वसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरी वरा। ॐ नमः श्री वसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरी वरा। ॐ नमः श्री वसुन्धरा देव्यै। ॐ दिव्यरूपी सुरूपी च सौम्यरूपी वरप्रदा वसुन्धरी वसुन्धारी वसुश्री श्रीकरी वरा।